संबंधत्वा संभवात् तर्हि पदपदार्थयोर्मध्ये सम्बन्धः शक्तिः पदस्य पदार्थेन साकं कः सम्बन्धः शक्ति संबंध सा च शक्तिः कः का इति जिज्ञासायां सर्वप्रथमं नैयायिकैः स्वकीयं मतम् उपस्थापितम् तेषां मतं विद्यते ईश्वरेच्छैव शक्तिः तस्याः ईश्वरेच्छायाः स्वरूपम् अस्मात् शब्दात् अयमर्थो बोधव्यः अमुं पदम् अमुम् अर्थं बोधयतु या एतादृशी या ईश्वरेच्छा वर्तते सा एव ईश्वरेच्छा पदपदार्थयोः सम्बन्धः सा एव शक्तिः एतत् सर्वं गतदिवसे मया अध्यापितम् अद्य इदानीं खण्डनं क्रियते नागेशभट्टेन नैयायिकाभिमत ईश्वरेच्छायाः खण्डनं तैः क्रियते नैयायिकैः यदुद्भावितम् ईश्वरेच्छैव शक्तिः सा शक्तिः समीचीना नास्ति तत्र कारणं किमस्ति तैः कारणम् उपस्थाप्यते शक्तिः का भवति शक्तिः तर्हि शक्ति स्वीकारे किम किम अभिप्रेतं भवति किम किम बीजम अपेक्षितं भवति यदि तानि सर्वाण्यपि बीजानि ईश्वरेच्छायां सन्ति तदा अवश्यं पदपदार्थयोर्मध्ये शक्तित्वेन ईश्वरेच्छायाः स्वीकरणं करणीयम् यदि तानि बीजानि ईश्वरेच्छायां नैव सन्ति तदा इयम् ईश्वरेच्छा शक्तिः इति वक्तुम् अशक्यम् तर्हि कानि कानि बीजानि अभिप्रेतानि शक्ति स्वीकारे तर्हि सर्वप्रथमं नागेशैरुच्यते सा एव शक्तिः भवति यत्र यस्यां वा शक्तौ संबंधत्वम् अपेक्षितम् यदि संबंध लक्षणं शक्तौ गच्छति तदैव शक्ति इति व्यवहारः कर्तुं शक्यते यदि संबंधस्य लक्षणमेव न गच्छति तदा शक्ति इति व्यवहारः कर्तुं नैव शक्यते सा एव शक्तिः यत्र संबंधस्य लक्षणं गच्छति संबंधस्य किं लक्षणं तदा कथयति संबंधः स एव भवति यः दुष्टः एवं दुष्टत्वे सति प्रतियोगी अनियोगी भिन्नत्वे सति विशेष विशेषण पदार्थाभ्यां भिन्नः प्रतियोगी अनियोगी भिन्नः द्वयोः यः तेन विशिष्ट बुद्धिश्च जायते एवं भूतः यः भवति स एव सम्बन्धः यः सम्बन्धः एतादृशं सम्बन्धस्य स्वरूपं गच्छति सा एव शक्तिः सर्वेषां दार्शनिकानां मते न केवलं वैयाकरणानां नैयायिकानामपि सर्वेषां दार्शनिकानां मते यदि सम्बन्धत्वम् अस्ति ईश्वरेच्छायाः तदैव तस्याः शक्तित्वं स्वीकार्यम् यदि ईश्वरेच्छायाः सम्बन्धत्वं नास्ति तदा ईश्वरेच्छा इति शक्तिः इति वक्तुम् अशक्यम् तस्यैव खण्डन विधौ सः कथयति तन्न कारणं किमस्ति तदा कथयति इच्छायाः सम्बन्धत्वा संभवात् स एव शक्तिः यत्र सम्बन्धत्वं संभवति अतएव यानि यानि बीजानि अपेक्षितानि तानि बीजानि ईश्वरेच्छायां नैव सन्ति प्रथमं बीजं संबंधत्वस्य स्थितिः संबंधत्व संभवम् यत्र संबंधत्वं संभवति सा इति प्रथमं कारणम् ईश्वरेच्छायां नागेशः कथयति संबंधत्वा संभवः अत्र संबंधत्वमेव नास्ति यदि संबंधत्वं नास्ति तदा ईश्वरेच्छा शक्तिः पदपदार्थयोर्मध्ये इति वक्तुम् अशक्यम् किन्तु संबंधत्वा संभवात् किं कारणं यत् इच्छायां संबंधत्वं नास्ति कारणं किमस्ति तदा लिखति संबंधिनो इत्यस्य अर्थः तत्र संबंधिद्वयं वर्तते
उभयोः संबंधिनोः आश्रयता नियामकत्वा भावेन इच्छायाः संबंधत्वा संभवात् संबंधिनोः आश्रयता नियामकत्वा भावेन इति हेतु तैः दीयते। कुत्र इच्छायाः संबंधत्वा संभवम् किं कारणं संबंधिनोः आश्रयता नियामकत्वा भावेन। तर्हि संबंधिनोः आश्रयता नियामकत्वं यत्र तत्रैव संबंधत्वम्। यत्र संबंधिनोः आश्रयता नियामकत्वम् संबंधी संबंध एकम एकः संबंधी पदमिति एकश्च संबंधी अर्थः। तर्हि पदे अर्थे इति संबंधी द्वये आश्रयता नियामकत्वेन इच्छायाः आवश्यकत्वम्। इच्छा आश्रयता नियामकत्व संबंधेन पदेपि स्यात् पदार्थेपि स्यात्। आश्रयता नियामकत्वेन संबंधेन आश्रयता नियामकत्वेन इच्छा न पदे विद्यते न वा पदार्थे विद्यते। तर्हि संबंधिनोः संबंधिद्वये प्रतियोगिनी अनियोगिनी च प्रतियोगी पदम अनियोगी च पदार्थः। तर्हि पदे पदार्थे इति संबंधिद्वये इच्छा आश्रयता नियामकत्वम् इच्छायां नास्ति। नहीं तत्र इच्छा संबंधेन इच्छा संबंधेन इदं पदम पदार्थवत् इच्छा संबंधेन पदम पदार्थवत् इति व्यवहारो न भवति। इदं पदम पदार्थवत् इति व्यवहारो न भवति। यह पद पदार्थ वाला है। यथा संयोग संबंधेन अयम पुरुषः धनीति धनवान धन संबंधी। तर्हि संयोग संबंधेन धनम पुरुषे तिष्ठति। संयोग संबंधेन पुरुषे तिष्ठति। अतएव संयोगः अयम संबंधः आश्रयतायाः नियामकः। अतः संयोगे आश्रयता नियामकत्वं विद्यते। संयोगे आश्रयता नियामकत्वं विद्यते। संयोग संबंधेन कश्चित् आश्रयो भवति। संयोग संबंधेन पुरुषः कश्चित् धनस्य आश्रयो भवति। आहोषित स्वस्वामी भाव संयोगः नहीं स्वस्वामी भाव संबंधेन अयम पुरुषः धनस्य आश्रयो भवति। इदं भूतलं संयोग संबंधेन घटस्य आश्रयः विद्यते। तर्हि संयोगः यथा इदं भूतलं घटवत् संयोगेन एतादृशी या आश्रयता तस्याः आश्रयतायाः नियामकत्वं कुत्र संयोगे। यदि संयोगः न स्यात् तर्हि इदं भूतलं घटस्य आश्रयः इति वक्तुं नैव स्यात्। अतः इदं भूतलं घटस्य आश्रयः इति व्यवहारः संयोग संबंधेन क्रियते। अतः भूतलनिष्ठा या आश्रयता विद्यते। घट निरूपिता भूतलनिष्ठा या आश्रयता त्याः आश्रयतायाः नियामकत्वं संयोगे। अतएव संयोगस्य संबंधत्वम्। यत्र आश्रयता नियामकत्वं तत्रैव संबंधत्वम्। यातन्न स्वस्वामी संबंधेन स्वस्वामी भाव संबंधेन अयम पुरुषः धन आश्रय धनीति धन संबंधी धनाश्रय। तर्हि पुरुषे धनस्य आश्रयता विद्यते। पुरुषे अयम पुरुषः धनस्य आश्रयः। तर्हि आश्रयता पुरुषे तस्याः आश्रयतायाः नियामकः संबंधः स्वस्वामी भावः इति लोके सर्वत्र दृश्यते। एवमेव रीत्या इच्छायामपि यदि इच्छा शक्ति संबंध स्वरूपा तर्हि संबंधे आश्रयता नियामकत्वं विज्ञेयम्। यथा संयोगे स्वस्वामी भावे अन्येषु संबंधेषु आश्रय समवाये इदं द्रव्यं रूपवत्
रूपस्य इदं द्रव्यं तत्र आश्रयः, तर्हि आश्रयता द्रव्ये आश्रयतायाः नियामकः समवायः, तर्हि समवाये यथा आश्रयता नियामकत्वं, संयोगे यथा आश्रयता नियामकत्वं, तथा आश्रयता नियामकत्वम इच्छायाम अस्ति न वा इति विभावयन्तु सुधियः इति नागेशः कथयति। ज्ञातं न वा? यादृशः लौकिक व्यवहारः, अयं पुरुषः धनस्य आश्रयः, इदं द्रव्यं रूपस्य आश्रयः, एतेन संबंधेन यथा लौकिक व्यवहारः तथा इच्छायां व्यवहारो न दृश्यते। इदं पदं पदार्थवत् इच्छा संबंधेन इति व्यवहारो न भवति। किम एतादृश व्यवहारः दृश्यते? न दृश्यते। पदम आश्रयः कस्य? पदार्थस्य। पदार्थस्य आश्रयः पदम। यदि पदम पदार्थस्य आश्रयः केन संबंधेन? नैयायिक उच्यते इच्छा, इच्छा संबंधेन। किम इच्छा संबंधेन? तर्हि आश्रयता पदार्थस्य यः आश्रयः पदम, तस्मिन् पदे किम आश्रयता विद्यते? तर्हि इच्छा संबंधेन अयम् आश्रयः अस्ति। तदा उच्यते न कुत्रापि एवं भूतः व्यवहारः दृश्यते यद् इच्छा संबंधेन इदं पदम पदार्थस्य आश्रयः आश्रयता नियामकत्वम् इच्छायां न दृष्टम्। अतः इच्छायां किं नास्ति? आश्रयता नियामकत्वं नास्ति। संबंधः स एव भवति यत्र आश्रयता नियामकत्वं विद्यते, यथा संयोगे, यथा समवाये, यथा स्वस्वामी भावे, तथा इच्छायां न दृश्यते। ज्ञातं न वा? अतएव कथयति संबंधिनोः आश्रयता नियामकत्वा भावेन संबंधित द्वय मध्ये, संबंधिनो मन इत्यस्य अर्थः संबंधित द्वयस्य सत्वे नहीं एका संबंधी एतस्य आश्रयः। ज्ञातं न वा? तर्हि पदे आश्रयता अस्ति किंतु आश्रयता नियामकत्वेन इच्छा नैव दृश्यते, न एतावान् व्यवहारः क्वचित् दृष्टः। अतः आश्रयता नियामकत्वाभावेन सर्वप्रथमं संबंधत्वम् एव नास्ति। यः संबंधः स एव शक्तिः। यत्र संबंधत्वमेव नास्ति तत्र शक्तिः इति वक्तुम् अशक्यम्। यथा यत्र यत्र मनुष्यत्वं स एव मानवः, यत्र मनुष्यत्वमेव नास्ति तदा अयं मानवः इति व्यवहारः कथं वक्तुं शक्यः? यतो हि मानव व्यवहारस्य उपजीव्यं मनुष्यत्वं। तर्हि शक्ति व्यवहारस्य उपजीव्यं संबंधत्वं। तादृशम् उपजीव्यमेव नास्ति तदा पदपदार्थयोः शक्तिः संबंधः इति कथं व्यवहारः भविष्यति? तस्मात् इच्छायाः संबंधत्वं नास्ति। अतः नैयायिकैः यदुच्यते शक्तिः स्वेच्छा शक्तिः पदपदार्थयोर्मध्ये संबंध रूपेण, तर्हि संबंध रूपेण शक्तिः तदा स्वीकार्या स्यात् यदा तत्र संबंधत्वं स्यात्। संबंधत्वं कुत्र भवति? यत्र आश्रयता नियामकत्वम्। तर्हि संबंध आश्रयता नियामकत्वेन संबंधत्वस्य निग्रहः निश्चयो। स एव संबंधः प्रथमम् आश्रयता नियामकत्वेन यः विवक्षितः, तर्हि आश्रयता नियामकत्वं नास्ति। इदं पदम् आश्रयः पदार्थस्य, तत्र पदे या पदार्थस्य आश्रयता विद्यते तस्या नियामकत्वम् इच्छायां नास्ति। पदे पदार्थे इच्छा तिष्ठति न वा इति अन्यः विचारः। विशिष्ट बुद्धिः नियामकः अस्ति न वा इच्छायाम् इति अन्यः विचारः। दुष्टः अस्ति न वा इति अन्यः विचारः। सर्वप्रथमम् एकः विचारः आगतः यदि इच्छायाम् आश्रयता नियामकत्वं नास्ति। ज्ञातं न वा? अतः आश्रयता नियामकः एव संबंधः भवति। समझ में? ज्ञातं न वा? इति संबंधत्वा संभवात्
संबंधिनो ज्ञातम। हाँ अग्रे इदानीं संबंधस्य लक्षणम्। अत्र संबंधत्वं नास्ति। कथं? यदि संबंधत्वं सिद्धेत, आदौ यदि संबंधत्वं सिद्धेत तदा तस्याः ईश्वरेच्छायाः शक्तित्वं स्यात्। यदि संबंधत्वं सिद्धेत तदा किं स्यात्? ईश्वरेच्छायाः शक्तित्वम् आगच्छेत्। संबंधत्वमेव नास्ति तर्हि शक्तित्वं नास्ति। संबंधत्वं शक्तित्व स्वरूपम्। संबंधत्वं शक्तित्व स्वरूपम्। यदि संबंधत्वं सिद्धेत तस्याः शक्तित्वम् आगच्छेत्। यथा आधारादे भाव, स्वस्वामी भाव, संयोग संबंध, समवाय संबंध, एतेषु सर्वेष्वपि आश्रयता नियामकत्वेन संबंधत्वं विद्यते। ज्ञातम्? अतः संबंधत्वे एतेषां संबंधत्वम् अयं संबंधः इति। किन्तु ईश्वरेच्छायां संबंधत्वं नास्ति, अतः शक्तिरपि नास्ति। इयं शक्तिः इति वक्तुम् अशक्यम् इति एकं कारणम्। द्वितीयं संबंधस्य यत् स्वरूपं शिष्टैः विहितं तत्स्वरूपमपि इच्छायां न गच्छति। आश्रयता नियामकत्वम् अस्ति न वा इति अन्या कथा। किन्तु आश्रयता नियामकत्वम् अस्ति न वा इत्यन्या कथा। किन्तु संबंधस्य लक्षणमपि न गच्छति। संबंधस्य किं लक्षणम्? इति अभियुक्त व्यवहारात् संबंधत्वा संभव। ज्ञातम्? आश्रयता नियामकत्वेन इच्छायाः संबंधत्वा संभवात् किंच अभियुक्त व्यवहारात् कः संबंधः भवति? यह संबंधः संबंधिद्वय भिन्न भिन्नत्वे सति। संबंधिद्वय भिन्न। यथा घटवद् भूतलम् इत्यत्र संयोगस्य द्वौ संबंधिनौ वर्तेते। एकः संबंधी घटः अपरश्च भूतलम् इति। ज्ञातं न वा? अनयोः भिन्नः संबंधः कः संयोगः? अयं संयोगः संबंधिद्वय भिन्नः वर्तते। दुष्टः अपि वर्तते। द्वयोः तिष्ठति। अस्मिन्नपि संबंधिनि तिष्ठति, एतस्मिन्नपि संबंधिनि तिष्ठति। घटे संयोगः तिष्ठति। अयं संयोगः घटभूतलयोः यः संयोगः सः संयोगः घटे तिष्ठति। केन संबंधेन? समवाय संबंधेन संयोगः तिष्ठति। संयोग संबंधेन घटः तिष्ठति भूतले। संयोगः केन संबंधेन तिष्ठति? समवाय संयोगः तिष्ठति कुत्र? घटे समवाय संबंधेन। भूतले भी संयोगः समवायेन। अतः संबंधिद्वयं भिन्नः अद्वयोः तिष्ठत्यपि। घटेपि संयोगः समवायेन, भूतलेपि संयोगः समवायेन। तो संबंधिद्वय भिन्नत्वमपि संयोगस्य, दुष्टत्वमपि संयोगस्य। ज्ञातं न वा? एवं आश्रयतया आश्रयतया विशिष्ट बुद्धि नियामक इदं पदम पदार्थ विशिष्टम। एतादृशी विशिष्टा बुद्धि आश्रयत्वेन अपेक्षिता। यदि इदं पदम पदार्थस्य आश्रयः तदा अवश्यं पदम पदार्थ विशिष्टम। पदार्थ पदे यदा स्थास्यति तिष्ठति तदैव विशिष्ट बुद्धि अपेक्षिता पदार्थ विशिष्टम पदम। अयं पुरुषः धन विशिष्टः। कथम? यतः इदं धनम पुरुषे तिष्ठति अतएव धन विशिष्टा इति व्यवहारो भवति। यदि इच्छा संबंधेन इदं पदम पदार्थ विशिष्टम स्यात्। पदार्थवत् इदं पदम इत्याकारक आश्रय व्यवहारस्य
तदा विशिष्ट बुद्धि स्यात्। तर्हि पदार्थ विशिष्टं पदम अयं व्यवहारः आश्रयतया भवितुं नार्हति। आश्रयतया ज्ञातं वा? नहि पदार्थः पदस्य आश्रयः इच्छा संबंधेन। यदि यथा स्वस्वामी भाव संबंधेन धनस्य आश्रयः पुरुषः, अतएव धन विशिष्टः पुरुषः वैशिष्ट्यं च स्वस्वामी भावेन एतादृशी बुद्धिः भवति आश्रयतया। अत्र आश्रयतया विशिष्ट बुद्धिरपि नास्ति। ज्ञातं वा? संयोग संबंधेन घटः भूतले अस्ति, भूतलस्य आधेरः आधे आधारः अस्ति, आधाराधे भावः आश्रय आश्रयी भावः विद्यते, अतएव घट विशिष्टं भूतलम संयोगेन इति विशिष्टा बुद्धि भवति। नहीं अत्र पदार्थः से आश्रयः इदं पदम जेन पदार्थ विशिष्टं पदम एतादृशी विशिष्टा बुद्धि स्यात्। अतः विशिष्ट बुद्धिरपि आश्रयतया नास्ति इच्छायां। न इयं दुष्टा विद्यते। दुष्टा विद्यते तत्र पदेपि इच्छायाः आवश्यकत्वं, यथा संयोगः तिष्ठति भूतले। यदि पदे इच्छा कदाचित् तिष्ठेत तदा इच्छावत् पदम इति व्यवहारः लोके कदाचित् स्यात्, किंतु इच्छावत् पदम न भवति, इच्छावान् मनुष्यः भवति, किंतु कदाचित् पदमपि इच्छति। यदि नेच्छति तदा पदमिति व्यवहारो न भविष्यति। तस्मात् इच्छा पदे नास्ति। यदि तिष्ठेत् तदा अवश्यम अयं व्यवहारः स्यात्। किंच यदि अपरः यः संबंधी पदार्थः अर्थः तस्मिन् अर्थे यदि इच्छा कदाचित् तिष्ठेत तदा अयम् अर्थः इच्छावान् इति व्यवहारः कदाचित् श्रूयेत, किंतु एतावान् व्यवहारः न कदाचित् कैश्चित् श्रूयते। अतः इच्छा न पदार्थे विद्यते न पदे विद्यते। यदि पदे इच्छा कदाचित् स्यात् तदा अवश्यम इच्छावत् पदम इति व्यवहारः स्यात्। इच्छावान् शब्दः अयं व्यवहारः स्यात्। तर्हि इच्छावान् घटः इति व्यवहारो न भवति, यतोहि इच्छा घटे नास्ति। इच्छावान् अयं कम्बुग्रीवादिमत अयं पदार्थः इच्छावान् इति व्यवहारः न कैश्चित् दृश्यते। इच्छावान् मनुष्यः एवं भूतः व्यवहारः भवति। मनुष्यः इच्छति, ज्ञातं न वा? तर्हि इच्छा दुष्टैव नास्ति। संबंधी द्वे इच्छा अस्ति एव नहीं, तर्हि इच्छायां दुष्टत्वं नास्ति। संबंधी द्वे भिन्नत्वेपि दुष्टत्वं नास्ति। आश्रयतया विशिष्ट बुद्धि नियामकत्वमपि नास्ति। आश्रयतया यथा आश्रयतया अयं पुरुषः धन विशिष्टः इति एतादृशी विशिष्टा बुद्धिः, आश्रयतया भूतलं घट विशिष्टं तदवत् पदार्थ विशिष्टं पदम पदार्थवान् अयं शब्दः एतावान् व्यवहारः आश्रयतया इच्छा संबंधेन न भवति। अतः विशिष्ट बुद्धि आश्रयतया विशिष्ट बुद्धि नियामकत्वमपि इच्छायां नास्ति, दुष्टत्वमपि इच्छायां नास्ति। अतः संबंधस्य लक्षणमेव न गच्छति। यदि संबंधस्य लक्षणं न गच्छति तदा संबंधत्वम् असंभवम्। यदि संबंधत्वम् असंभवम् तदा शक्तित्वमपि असंभवम्, यतोहि शक्ति स्वीकारे संबंधत्वम् उपजीव्यम्। अतः ईश्वरेच्छा शक्ति नास्ति इति महता समुद्घोषेण नागेश भट्टेन इच्छायाः शक्तित्वं विखंडितम्। ज्ञातम्? अतएव कथयति संबंधो हि संबंधिद्वय भिन्नत्वे सति दुष्टत्वे सति आश्रयतया विशिष्ट बुद्धि नियामकः इति शिष्टानां पुरुषाणां विदुषां व्यवहारः। तस्मात् व्यवहारात् अत्र संबंधस्य लक्षणम् अस्माभिः अभ्युप्येते। एतादृशं संबंध लक्षणम् ईश्वरेच्छायां न गच्छति। अतः संबंधत्वा असंभवम् सति संभव संबंधस्य अस्तित्वं नास्ति। ज्ञातम्? यथा उदाहरण दृष्टान्तमपि तैः उपस्थाप्यते। यथा घटवद् भूतलम् इत्यादौ संयोग रूपः संबंधः संबंधिभ्यां भिन्नः दुष्टः घटेपि अस्ति भूतलेपि अस्ति। दुष्टः घट निरूपित संयोगवान संयोग आश्रयः भूतलः, घट निरूपित विशिष्टा बुद्धि भूतले है कि नहीं? घट निरूपित तरी पदार्थ निरूपित इच्छावत् पदम इति व्यवहारो न हो। पदार्थ निरूपित
इच्छा वान शब्दः इति व्यवहारो न भवति। ज्ञातं न वा? तर्हि यथा घट निरूपित संयोगवान संयोगवत भूतलम इति विशिष्ट बुद्धि है कि तथैव न तत्र घट शब्दः इच्छावान घटार्थो वा इच्छावान इति व्यवहारः। घटः इच्छावान इति व्यवहारो न भवति। शब्दः इच्छावान अर्थो वा इच्छावान इति व्यवहारो न भवति। मनुष्यः इच्छावान इति व्यवहारः। अतः आश्रयतया तत्र विशिष्ट बुद्धि नास्ति। यदि इच्छा पद पदार्थे तिष्ठेत तदा अवश्यम आश्रयतया एतत् पदार्थ विशिष्टम पदम एतावान व्यवहार स्यात्। अतः इच्छायाः संबंधत्वम इदानीं शक्तित्व नास्ति। अतः नैयायिकैः पदपदार्थयोर्मध्ये या ईश्वरेच्छा रूपा शक्ति ही अंगीकृता सा शक्ति ही तत्र व्याकरण संप्रदाये समीचीना नास्ति। ज्ञातम्? एवंच तस्मात् किं करणीयम्? पदपदार्थयोर्मध्ये कः सम्बन्धः? तस्मादित्यस्य अर्थः ईश्वरेच्छायाः तत्र शक्तित्वा संभवात्। ईश्वरेच्छायां शक्तित्वा संभवात् तत्र उच्यते तरी पदपदार्थयोः संबंधांतरम शक्ति। तरी संबंधांतरम कथम उच्यते? अन्यः संबंधः संबंधांतरम। तरी ईश्वरेच्छायां संबंधः एव नास्ति। तरी अन्यः संबंधः इति कथं वक्तुं शक्यते? अयं विग्रहः कथं भविष्यति? यदि कदाचित् इच्छायां संबंधत्वं स्यात् तदा उच्यते ईश्वरेच्छा संबंधात् रिक्तः संबंधः स्वीकर्तव्यः। ईश्वरेच्छा संबंधेव नास्ति तरी तद्भिन्नः संबंधः शक्ति स्यात् इति विग्रहः। अन्यः संबंधः इति विग्रहः कथं स्यात्? सर्वप्रथमम् उच्यते तत्र संबंधत्वं नास्ति, संबंधत्वस्य आभासः। संबंधत्वाभासः। तर्हि आभासिकं संबंधत्वमादाय कदाचित् ईश्वरेच्छायां यदि संबंध व्यवहारः तादृशं संबंध व्यवहारं स्वीकृत्य अन्य संबंधः संबंधांतरम् इति तत्र विग्रह युक्तं समासीयम् इदं पदम्। ज्ञातं? तर्हि पदपदार्थयोः संबंधांतरम् एव शक्तिः, अन्यः कश्चित् संबंधः पदपदार्थयोः स्वीकर्तव्यः। तदा वक्तव्यं कः संबंधः? तदा वैयाकरणैः स्वीयं मतं विशेषतः नागेशभट्टः स्वकीयं मतम् उपस्थापयति यद् मन्मते पदपदार्थयोर्मध्ये कः संबंधः यस्य संबंधस्य शक्तित्वम् अस्माभिः स्वीक्रियते। तदा वक्ति वाच्यवाचक भाव अपर पर्यायः। तर्हि वाच्यवाचक भाव यस्य यस्य यस्या शक्तेः द्वितीयं नाम, एकं नाम शक्तिः, अपरं नाम वाच्यवाचक भाव। सामान्यतया तस्य वाच्यवाचक भावस्य शक्ति इति व्यवहारः सर्वत्र क्रियते, किन्तु एतस्य वाच्यवाचक भावस्य सामान्यं नाम वर्तते शक्तिः। पदपदार्थयोः शक्ति इति व्यवहारः भवति। अतः अपर पर्यायावित् पर्यायत्वेन स्वीकृतावित्। ज्ञातं? तर्हि वाच्यवाचक भावः, वाच्यवाचक भावः वाच्यश्च वाचकश्च इति वाच्यवाचकौ तयोर्भावः वाच्यवाचक भावः। तर्हि वाच्यवाचकत्वं तस्यार्थः वाच्यवाचकत्वं। तर्हि वाच्यवाचकत्वम् अखण्डोपाधिः। न हि वाच्यवाचकत्वं तत्र वाच्यत्वं वाचकत्वं भिन्नं भिन्नं। वाच्यत्व निरूपित वाचकत्वं वाचकत्व निरूपितं या वाच्यत्वम् इति न स्वीक्रियते, अपितु वाच्यवाचकत्वम् इति अखण्डोपाधिः स्वरूपेण भासमानः कश्चित् धर्मविशेषः तत्र अस्माभिः अंगीक्रियते। यदि वाच्यवाचकत्वं स्वरूपेण भासमानः धर्मः स्वीक्रियते तर्हि अत्र संबन्धलक्षणं गच्छति न वा? आश्रयतया तत्र आश्रयता नियामकत्वेन संबन्धत्वम् अस्ति न वा? एतत् सर्वम् एतस्मिन् उपरि तत्र विचारः कर्तव्यः, येन शक्तित्वं सिद्धं स्यात्। ज्ञातं न वा? यानि यानि बीजानि वर्तन्ते तेषां सर्वेषां बीजानां समन्वयः अत्र कर्तव्यः। तदा विज्ञेयं वाच्यवाचकत्वं शक्तिः। वाच्यवाचकत्वं पदपदार्थयोर्भिन्नः, सम्बन्धिद्वये भिन्नः। पदरूप संबंधिनः भिन्नः, पदार्थरूपः यः सम्बन्धी तस्य भिन्नः। तर्हि सम्बन्धिद्वये भिन्नत्वं वाच्यवाचकत्वे अस्ति। ज्ञातं?
किंच तत्र दुष्टत्वं पदार्थेपि वाच्यवाचकत्वं स्वरूप संबंधेन तिष्ठति, पदेपि स्वरूप संबंधेन वाच्यवाचकत्वं तिष्ठति। पदेपि अयं संबंधः, पदार्थेपि अयं वाच्यवाचकत्वं स्वरूपेण भासमानः कश्चित् धर्म विशेषः। स्वरूपेण भासमानः धर्मः संबंधिद्वये स्वरूप संबंधेनैव तिष्ठति। ज्ञातं न वा? यथा पांडित्यं स्वरूपेण भासमानः धर्मः, कश्चित् पुरुषः पंडितः, तस्मिन् पंडिते पांडित्यं कश्चन धर्म विशेषः, तद् धर्म विशेषः पांडित्यं कुत्र? तत्रैव भाषते स्वरूपेण। स्वरूपम अवलोक्य तस्य निर्धारणं भवति। केचन एवं भूताः पदार्थाः भवन्ति, एवं भूताः जातयः भवन्ति, यासां जातीनां वर्गाणां विश्लेषणं तत्र स्वरूपेण क्रियते। अयं पक्षी कथं ज्ञायते? स्वरूपं विलोक्य। अयं साधुः कथं ज्ञायते? स्वरूपं विलोक्य। अतएव आकृति ग्रहणा जाति। अयं तटः कहे कथं ज्ञायते? तद्देशं विलोक्य तत्स्वरूपं विलोक्य। तटस्य स्वरूपं विद्यते, तटात्मकम् एतत् स्वरूपम् एतद्देशस्य। आकृतिं स्वरूपं विलोक्य कस्मिन् वर्गे? तर्हि तटवर्गे, पक्षिवर्गे, मनुष्यवर्गे, तर्हि तस्य तस्य वर्गस्य तत्र ज्ञानं भवति। ज्ञातं न वा? तदेव उच्यते तत्र संबन्धिद्वय भिन्नत्वम् अस्ति। यतो हि वाच्यवाचकत्वम् अखण्डोपाधिः आकाशत्ववत्, यथा आकाशत्वम् अखण्डोपाधिः स्वरूपेण भासमानः कश्चित् धर्म विशेषः, तद्वदेव वाच्यवाचकत्वं नेयं जातिः स्वरूपेण भासमानः कश्चित् धर्म विशेषः। अयं धर्मः पदेपि पदार्थेपि स्वरूप संबंधेन किंच आश्रयतया वाच्यवाचकत्व संबंधेन पदार्थः पदे तिष्ठति, पदार्थः पदे तिष्ठति। अतः आश्रयतया पदार्थस्य आश्रयतया विशिष्ट बुद्धि नियामक। विशिष्ट बुद्धि पदार्थ निरूपित वाच्यवाचकत्व विशिष्टः शब्दः एतादृशी या विशिष्टा बुद्धिः तस्याः बुद्धेः नियामकत्वं। यतः अयं सम्बन्धः तिष्ठति पदे, एतत् सम्बन्धेन पदार्थोऽपि तिष्ठति, अतः आश्रयतया विशिष्टा या बुद्धिः पदार्थवान् शब्दः पदार्थ विशिष्ट शब्दः एतादृशी या विशिष्टा बुद्धि तस्याः विशिष्टायाः बुद्धेः नियामकत्वमपि वाच्यवाचकत्वे, अतः वाच्यवाचकत्वम् इत्यत्र संबन्धत्वं गतं सति संबन्धत्वे शक्तित्वं सिद्धं, तस्मात् इयमेव शक्तिः। ज्ञातम्? इत्येवलम्